ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಇವತ್ತು ಹೋಲಿ ಹುಣ್ಣಿಮೆ ಕೆಲವರು ನಾಳೆ ಕೂಡ ಹೋಲಿ ಹುಣ್ಣಿಮೆಯನ್ನು ಆಚರಿಸುತ್ತಾರೆ ಈ ದಿನ ನಾವು ನರಸಿಂಹದೇವರ ಒಂದು ಅಪರೂಪದ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಕಾರಣವಿಲ್ಲದೆ ಆಗುತ್ತಿರುವ ಭಯದಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ದುಷ್ಟಶಕ್ತಿ ನಾಶವಾಗುತ್ತದೆ ಮತ್ತು ಸಕಾರಾತ್ಮಕ ಶಕ್ತಿ ಹೆಚ್ಚುತ್ತದೆ ಹಾಗಾಗಿ ತಪ್ಪದೆ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿ ಇಂದಿನ ಮನೆ ಮದ್ದು ಹೀಗಿದೆ ಚರ್ಮದ ಸೋಂಕನ್ನು ತಡೆಗಟ್ಟಲು ಮತ್ತು ಮುಖದ ಕಾಂತಿಯನ್ನು ಹೆಚ್ಚಿಸಲು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಹೆಸರು ಕಾಳನ್ನು ಚೆನ್ನಾಗಿ ಬಿಸಿ ಮಾಡಿ ಮಿಕ್ಸಿಯಲ್ಲಿ ಹಾಕಿ ನುಣ್ಣಗೆ ಹಿಟ್ಟು ಮಾಡಿಕೊಳ್ಳಿ ನಂತರ ಈ ಹಿಟ್ಟಿಗೆ ಸ್ವಲ್ಪ ರೋಸ್ ವಾಟರ್ ಹಾಗೂ ನಿಂಬೆಹಣ್ಣಿನ ರಸವನ್ನು ಹಾಕಿ ಚೆನ್ನಾಗಿ ಕಲಸಿಕೊಳ್ಳಿ ನಂತರ ಈ ಪೇಸ್ಟನ್ನು ಮುಖಕ್ಕೆ ಲೇಪಿಸಿಕೊಳ್ಳಿ ಹದಿನೈದು ನಿಮಿಷದ ನಂತರ ಮುಖವನ್ನು ತೊಳೆಯಿರಿ ಮುಖದ ಕಾಂತಿ ಹೆಚ್ಚಾಗುತ್ತದೆ ಈ ಪೇಸ್ಟ್ ಅನ್ನು ಸ್ನಾನ ಮಾಡುವ ಹದಿನೈದು ನಿಮಿಷದ ಮುಂಚೆ ಹಚ್ಚಿ ಸ್ನಾನ ಮಾಡಿದರೆ ಚರ್ಮದ ಸೋಂಕು ಬರದೇ ಇರುವ ಹಾಗೆ ತಡೆಗಟ್ಟಬಹುದು ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರ ಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ನೃಸಿಂಹಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः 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 नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ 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 नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ओ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ओ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ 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 नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वम् होलिबालिशैः ओ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वम् होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता होली होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं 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 होलीबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः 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 नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वम् होलिबालिशैः ओ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वम् होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वम् होलिबालिशैः ओ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वम् होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं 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 होलिबालिशैः नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होनिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होनिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वम् होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वम् होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं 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 होलिबालिशैः नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वम् होलिबालिशैः ओ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वम् होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वम् होलिबालिशैः ओ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वम् होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं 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 होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वम् होलिबालिशैः ओ नृसिंहाय नमः अहकूटा भयत्रस्तैः कृता त्वम् होलिबालिशैः ॐ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं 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 होलिबालिशैः ओ नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः ॐ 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 नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः नृसिंहाय नमः अहकूटाभयत्रस्तैः कृता त्वं होलिबालिशैः